नमस्कारः। किमर्थं कस्यचित् कवेः काव्यं बहुकालं यावत् जीवति, अन्यस्य तु काव्यं शीघ्रमेव विस्मृतं भवति? किं तस्य कारणं? केवलं शब्दसौन्दर्यम् अथवा केवलम् अलङ्काराः? न। भारतीयकाव्यशास्त्रस्य आचार्याः वदन्ति यत् काव्यस्य वास्तविकं सौन्दर्यं गुणेषु एव निहितं। यथा मनुष्यस्य शरीरं भूषणैः अलङ्कृतं भवति, किन्तु यदि तस्य अन्तःकरणे सौन्दर्यं नास्ति तर्हि तस्य शोभा दीर्घकालं यावत् न तिष्ठति। एवमेव काव्यस्यापि अलङ्काराः तस्य भूषणानि भवन्ति, किन्तु गुणाः तस्य आत्मधर्मभूताः भवन्ति। अतएव काव्यसौन्दर्यस्य रहस्यं काव्यगुणेषु एव विद्यते। अतः अत्र समासेन काव्यप्रकाशदिशा गुणविवेचनम् इति विषयं किञ्चित् पठामः। सर्वादौ गुणस्य लक्षणं। ये रसस्याङ्गिनो धर्माः शौर्यादय इवात्मनः उत्कर्षहेतवस्ते स्युरचलस्थितयो गुणाः। अर्थात यथा आत्मनः उत्कर्षहेतवः शौर्यादयः गुणाः भवन्ति, तात्पर्यमस्ति शौर्यं, धैर्यम्, उदारता, दया इत्यादयः मनुष्यस्य उत्कर्षस्य कारणं भवन्ति गुणाः। तथैव काव्ये ये अंगिनः रसस्य उत्कर्ष हेतवो धर्माः ये खलु तस्य शोभां वर्धयन्ति तेव गुणाः इति कथ्यन्ते। अत्र एकं पदमस्ति अचलस्थितयः इति। अर्थात् गुणाः काव्ये स्थिररूपेण भवन्ति। अलङ्कारः कदाचित् भवति कदाचित् न भवति, किन्तु गुणाः काव्ये स्थायीरूपेण स्थिताः भवन्ति। एवमस्य लक्षणस्य अभिप्रायो वर्तते यथा शौर्यादयः गुणाः मनुष्यस्य व्यक्तित्वम् उन्नतं कुर्वन्ति, तथैव माधुर्यादयः गुणाः काव्ये रसस्य सौन्दर्यं वर्धयन्ति। गुणानां संख्यां निर्धारयन् आचार्य मम्मटः पूर्वाचार्यस्य वामनस्य मतमपि खण्डयन् कथयति माधुर्योजः प्रसादाख्यास्त्रयस्ते न पुनर्दश। अर्थात ते गुणाः त्रय एव भवन्ति, माधुर्यम्, औजः, प्रसादश्च, न पुनर्दश। अर्थात आचार्य वामनः 10 शब्दगुणान् 10 अर्थगुणान् च अङ्गीकरोति। तस्याभिमतस्य खण्डनं कुर्वन् अत्र आचार्य वदति न पुनर्दश इति। क्रमशः एतेषां त्रयाणां गुणानां लक्षणं, व्यञ्जकवर्णान्, उदाहरणं च अत्र वयं जानीमः। माधुर्यगुणस्य लक्षणम्। आह्लादकत्वं माधुर्यं शृङ्गारे धृतिकारणं करुणे विप्रलम्भे तच्छन्ते चातिशयान्वितम्। आह्लादकत्वं माधुर्यम् अर्थात यदा काव्यश्रवणेन श्रोतृहृदये आह्लादः उत्पद्यते, धृतिकारणम् अर्थात चित्तस्य अथवा चित्तं स्निग्धतया द्रवितम् इव भवति, मनसि कोमलभावो जायते, तदा तत्र माधुर्यगुणः भवति। शृङ्गारे गुणोऽयं सामान्यतः शृङ्गारे अर्थात संभोग शृङ्गारे भवति, किन्तु करुणे विप्रलम्ब शृङ्गारे शान्तरसे च उत्तरोत्तरम् आधिक्यम् अतिशयान्वितं चमत्कारजनकं भवति। माधुर्यगुणस्य व्यञ्जकवर्णाः के? मूर्ध्नि वर्गान्त्यगः स्पर्श अटवर्गारणौ लघु अवृत्तिर्मध्यवृत्तिर्वा माधुर्ये घटना तथा।
माधुर्ये अर्थात माधुर्य गुणे अटवर्गाः स्पर्शाः टवर्गरहिताः स्पर्शाः नाम कादयो मावसानाः स्पर्शाः ककारात् आरभ्य मकारं यावत् टवर्गरहिताः ये वर्णाः सन्ति ते अत्र व्यञ्जकवर्णाः सन्ति। मूर्ध्नि वर्गान्त्यगाः वर्णाः यथा अंग भंग संत पंप चंच तंत इत्यादयः व्यञ्जकवर्णाः अत्र भवन्ति। रणौ लघु लघु रकारवर्णाः लघु णकारवर्णापि अत्र भवतः व्यञ्जकत्वेन। अस्मिन् माधुर्ये गुणे अथवा अस्मिन् माधुर्य गुणे अवृत्तिः अर्थात समास रहिता रचना भवति अथवा मध्यवृत्ति स्वल्प समासा रचना अत्र भवति। माधुर्य गुणस्य उदाहरणम् अनंगरंग प्रतिमं तदंगम भंगीभिरंगी कृतमानतांग्या कुर्वन्ति यूनां सहसा यथैताः स्वान्तानि शान्ता परचिन्तनानि। अत्र वयं पश्यामः गकार अन्त्येन वर्णेन गकारेण सहितः अस्ति। नंग रंग तदंग भंग रंग इत्यादि। तथैव तकारोपि अन्त्येन वर्णेन नकारेण सहितः अस्ति। कुर्वन्ति स्वान्तानि शान्ता चिन्त इत्यादि। वर्णानाम् एतादृशी रचना यत्र भवति तत्र माधुर्यम् अत्र माधुर्यम् अस्ति। अधुना वयं काव्यगुणेषु द्वितीयं गुणम् ओजो गुणं विचारयामः। ओजो गुणस्य लक्षणमस्ति दीप्त्यात्मविस्तृतेर्हेतोरोजो वीररसस्थिति बीभत्सरौद्ररसयोस्तस्याधिक्यं क्रमेण च। अर्थात यत्र काव्ये शब्दैः वाक्यैर्वा आत्मविस्तृतेर्हेतुः अर्थात चित्तविस्तारस्य हेतुभूता दीप्तिः जायते नाम तेजस्विता जायते तत्र ओजो गुणः भवति। गुणोऽयं सामान्यतः वीररसे भवति परन्तु बीभत्सरसे रौद्ररसे च क्रमशः तस्य ओजो गुणस्य आधिक्यं नाम विशेष चमत्कारजनकत्वं भवति। एतदपि वक्तुं शक्नुमो यत्र काव्ये पराक्रमवर्णनं युद्धवर्णनम् उत्साहवर्णनं दृश्यते तत्र ओजो गुणस्य प्राधान्यं भवति। ओजो गुणस्य व्यञ्जकवर्णाः के भवन्ति? योग आद्य तृतीयाभ्याम् अन्त्ययो रेणतुल्ययोः टादि शशौ वृत्तिदैर्घ्यं गुंफ उद्धत ओजसी। ओजो गुणे प्रायः संयुक्त वर्णानां प्रयोगः अधिकः भवति। अत्र लिखितमस्ति ओजसी अर्थात ओजो गुणे विशेषतः आद्य तृतीयाभ्याम अर्थात प्रथम तृतीय वर्णाभ्याम सह अन्त्ययो योगः अर्थात द्वितीय चतुर्थयोः योगो भवति। रेण अर्थात कस्यापि वर्णस्य रवर्णेन सह योगः यथा वक्र वज्र वप्र तक्र इत्यादि। तुल्ययोः वर्णयोः योगः यथा वित्तं चित्तं उच्चैः एवं। अपि च टादि अर्थात टवर्गीय वर्णाः शशौ षश्च षश्च इति शशौ एते सर्वे वर्णाः अत्र ओजसि व्यञ्जकवर्णाः सन्ति। तथा च वृत्तिदैर्घ्यं दीर्घसमासः उद्धत गुंफः उद्धत रचना ओजसि ओजो गुणे भवति। ओजो गुणस्य उदाहरणमस्ति मूर्ध्नामुद्वृत्तकृत्ता विरलगलगलत् रक्तसंसक्तधारा धौतेशाङ्घ्रि प्रसादो पनत जय जगत् जातमिथ्या महिम्नां कैलासोल्लासनिच्छा व्यतिकरपिशुनोत्सर्पिदर्पोद्धुराणां दोष्णां चैषां किमेतत् फलमिह नगरी रक्षणे यत्प्रयासः।
अस्मिन् पद्ये संयुक्ताक्षराणां बहुलता, गाढ शब्दरचना, युद्धपराक्रमवर्णनं, दीर्घसमासप्रयोगाः इत्येतैः कारणैः ओजो गुणः अत्यन्तं प्रकाशते। प्रसादगुणस्य लक्षणं शुष्केन्धनाग्निवत् स्वच्छ जलवत् सहसैव यः व्याप्नोत्यन्यत् प्रसादोऽसौ सर्वत्र विहितस्थितिः। अर्थात यथा शुष्केन्धने अग्निः शीघ्रं व्याप्नोति, स्वच्छ जलं द्रुतमेव प्रसृत्य सर्वत्र गच्छति, तथैव यत्र काव्यशब्दः सहसैव श्रोतृहृदयं व्याप्नोति, अर्थं च अविलम्बेन बोधयति, तत्र प्रसादगुणो भवति। सर्वत्र विहितस्थिति अर्थात अयं गुणः केवलं केषुचित् रसेषु न, अपितु सर्वेषु रसेषु समानतया विराजते, शोभते। प्रसाद गुणस्य व्यञ्जकवर्णाः के? श्रुतिमात्रेण शब्दात्तु येनार्थ प्रत्ययो भवेत् साधारणः समग्राणां सप्रसादो गुणो मतः। अर्थात येन शब्देन समासेन अथवा यया रचनया श्रुतिमात्रेणैव श्रवणमात्रेणैव शब्दात् अर्थप्रत्ययो भवेत्, शब्दात् अर्थप्रतीतिर्भवेत्, स समग्राणां साधारणः अर्थात सर्वेषु वर्णेषु समासेषु सर्वासु च रचनासु विद्यमानः प्रसादो गुणः। अर्थात न तत्र क्लिष्टता, न दीर्घसमासभारः, न दुर्विज्ञेयता किमपि न, अपितु सरलता, स्पष्टता, अर्थस्य सुलभबोध्यता अत्र भवति। अतः आचार्य मम्मटः वदति, सर्वेषां काव्यगुणानां मध्ये सर्वसाधारणः सर्वोपयोगी च गुणः प्रसादगुणः विद्यते। प्रसादगुणस्य उदाहरणं परिम्लानं पीनस्तनजघनसङ्घादुभयतस्तनोर्मध्यस्यान्तः परिमिलनमप्राप्य हरितम् इदं यस्तन्यासं श्लथभुजलताक्षेपवलनैः कृशाङ्ग्यः सन्तापं वदति विसनीपत्रशयने। अत्र कविः विरहिण्याः कृशाङ्ग्याः स्थितिं वर्णयति। अत्र च शब्दकठिनता नास्ति, न क्लिष्टसमासप्रचुरता अस्ति, अर्थः सहसैव हृदये प्रतीयते। तस्मात् निष्कर्षतः वक्तुं शक्नुमः यत् यत्र काव्ये सरलशब्दप्रयोगाः, स्पष्टार्थावबोधः, अक्लिष्टवाक्यरचना दृश्यते, तत्र प्रसादगुणः भवति। एवं वयमत्र समासेन काव्यप्रकाशदिशा गुणविवेचनमिति विषयं ज्ञातवन्तः। धन्यवादाः। नमो नमः।